नमस्ते रुद्रमन्यव उदोद इषवे नमः नमस्ते यस्तु धन्वने बाहुभ्यामुदते नमः याद इषस्यवदमाशिवं बभूवदेदनुः शिवासरव्यायातपदयानो रुद्रमणया याते रुद्रशिवातनो रघोरा पापकासिने तयानस्तनवासन्तमया गिरिधन्त शिवेन वचसा त्वा गिरिसाच्छापधामसे यथा नः सर्वमिज्जगदक्ष्मकं सुमना असतो अभ्यभोजदज वक्ता प्रथमो दैव्योऽभिषगो अहीगस्य सर्वाण्यन्भयन् सर्वाश्च यातधान्यः असौ यस्ताम्रो अरुणबुधभभ्रस्वङ्गलः एजेमाकं रुद्राभिदो दक्षिश्रता सहस्रशो वैशाखं हेडयमहे असय्योऽवसर्पतिनीलग्रीवो विलोहितः उदयनं गोवा अदृषन्नदृषन्नतः आर्यः उदयनं विश्वाभूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोऽहं देभ्यो करं नमः प्रमुञ्च धन्वनत्स्वं भयोरार्त्नियोर्ज्यां यास्तदे हस्तशवपरादाभवेभ्यः नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च नमो नमो रथिभ्यो रथेभ्यश्च नमो नमो रथेभ्यः रथपतिभ्यश्च नमो नमस्तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः कुलेवधाय नमो हन्त्रे हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शिम्भवे च मयोभवे च नमः शिङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तेत्याय च कूल्याय च नमः पार्याय च फेन्याय च नमः सिकत्याय च प्रवाच्याय च नम हिरण्याय च वरपथ्याय च नमः किगुंसिलाय च क्षिषञ्जयोश्च धनुराय च वेदान्तस्यामदवरुद्रप्रणीतौ अघोरेभ्यो घोरेभ्यो घोरघोरघरेभ्यः सर्वेभ्यो सर्वद्रवेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः नमस्ते यस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय धर्मेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमः पार्वतीपतये हर हर महादेव हर हर महादेव हर हर महादेव।